तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो प्रचोदयात् स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देव धीमहि धियो यो नः प्रचोदयात्। हरि ओम। ब्रह्मा मुरारिस्त्रिभ्रान्तकारी भानु शशि भूमि सुतो बुध गुरु च शुक्रः शनि राहु केतु सर्वे ग्रह शांति करा भवन्तु। ॐ स्वाहा। सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरणे त्र्यंबके गौरी नारायणी नमोस्तुते। ॐ त्र्यंबकं यजामहे सुगन्धिं पुष्टि उर्वारुकमिव बन्धनान् मृत्योर्मुमुक्ष्ये मामृतात्। स्वाहा। त्र्यम्बकं यजामहे सुगन्धिं पुष्टि उर्वारुकमिव बन्धनान् मृत्योर्मुमुक्ष्ये मामृतात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् स्वाहा। नारायणाय विद्महे वासुदेवाय धीमहि तन्नः विष्णु प्रचोदयात् स्वाहा। अंजनाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् स्वाहा। एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दंती प्रचोदयात् स्वाहा। हरि ओम। सन्मुखे सन्मुखे जर्वास्वरूपं पूज्यत्रम् गुणनिधिम् आकाशपितरं सतारामं पञ्चं पातालमुखं वरुणते शिवमुखं श्री पार्वत्युवाच। कस्मिन् मासे कस्मिन् पक्षे कस्मिन् तिथौ कस्मिन् वासरे कस्मिन् नक्षत्रे कस्मिन् लग्ने उत्पन्न असो श्री महादेव आषाढ मासे कृष्ण पक्षे अर्धरात्रो मीन लग्ने चतुर्दश्यां शनिवासरे रोहिणी नक्षत्रे उदरमुखे दृष्ट पाताले अगोचर नाम। श्री पार्वती उवाच। क्व तस्य माता क्व तस्य पिता क्व तस्य गोत्रः कते जीव्या। श्री महादेव उवाच। अरुणस्य माता वरुणस्य पिता कौण्डिन्ये गोत्रे वनस्पति पुत्रं पावक नामकं वसुन्धरं चत्वारि शृङ्गात्रयो अस्य पादा द्विशीर्षे सप्त हस्तासो अस्य त्रिधा वृद्धो वृषभौरीर्वेति महान् आविवेशः निखिल ब्रह्मांड मुद्रे यस्य 12 सप्तजिभ्या काली कराली च मनोज्वा च सुलोहिताया च सुधूम्रवर्णा स्वलिङ्गिनी विश्वरूपी च देवी ललायमाना इति सप्त प्रथम अस्तो घृतम् स्वाहा। द्वितीय यवम् स्वाहा। तृतीय तिलम् स्वाहा। चतुर्थे दधि स्वाहा। पञ्चमे क्षीरम् षष्ठे श्रीखण्डम् सप्तमे मिष्टान्नम् एतानि सप्त अग्निर्भूर्जनानि इति सप्तजिभ्या प्रकाशयन्ते उदरमुखा धोमुखा भीमुखे सायं करोति घृतमिष्टान् आदि पदार्थाः महाविष्णु मुखे प्रवसन्ति सर्वे देवा ब्रह्मा विष्णु महेशस्तर्पयन्ति स्वाहा। अग्ने मीडे प्रोहितं यज्ञस्य देवमृतिविजं होतारमृत्नधात्मः स्वाहा। अग्निः पूर्वैभिरिषभिरीडयो नूत्नः वृत्सहे देवाम् अहवक्षते स्वाहा। अग्नेः नारह्यं सन्वतः पोखमेव दिवे दिवे यशसं वीरवत्तमं स्वाहा। अग्नेयं यज्ञं मध्ववरं विश्ववतां परिभूरसि स इददेवेषु गच्छते स्वाहा। अग्निर्होर्ता कवि क्रतौ सत्यः चित्रस्रवैस्तमः देवो दिवेभिरागमद स्वाहा। यदं गदा स्वसे त्वमग्ने भद्रं करिष्यसि त्वमेतः तत्सतमम् अङ्गिरः उपि त्व अग्ने दिवे दिवे दोषावस्त्रध्रिया वयं नमो भ्रान्तमेमसि। राजतं मधुनां गोपामृतस्य दीधिमं वर्धमानं स्वहदमे स्वाहा। सन्नः पीतेव सुहनवे अग्ने सुपायनो भव स च स्वानः स्वस्तये। इति श्री जम्ब भगवान प्रणतो गोत्राचार संपूर्ण। ओम सन्नो मित्रः संवरुणः सन्नो भवेत्वार्यमा सन्न इंद्रो बृहस्पति सन्नो विष्णुरुक्रमः। ओम नमो ब्रह्मणे नमस्ते वायु त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्माम भवतु तदुरक्तारम् अवतु अवतु मामवतुं वक्तारं स्वाहा। यथेमां वाचां कल्याणी मा वदानि जनेभ्य ब्रह्मचार्याभ्यां भव शूद्राय चार्याय च स्वाय चारणाय स्वाहा। वसो पवित्रमसि सतधारं वसो पवित्रमसि सहस्रधारं देवस्य त्वां सवितां पुनातो वसो पवित्रेण सतधारेण सुपव कामधुक्षः स्वाहा। सह विश्ववायु सह विश्वकर्मा सह विश्वध्याय इंद्र सत्वं भागे सोमेन तन्विष्णु हव्य कुम्भुरक्षः स्वाहा। विश्वानि देव सवितर दुरितानि परा शुभ यद्भद्रं तन्न आशुभ स्वाहा। ॐ अग्नये।